राम राम राम। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं। लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम्। सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत्। विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ। असाध्य साधक स्वामिन् असाध्यं तव किं वद रामदूत दया सिन्धो मत्कार्यं साधय प्रभो। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। Ram Ram Ram. Welcome to all of you for the 34th class of learning to chant Vishnu Sahasranama Stotram. My sincere salutations to all the elderly scholars who are with us in this journey. Dhanyavadaha. Thank you for all of you for joining today's class. So as you saw last week, we almost learned the Vishnu Sahasranama, which is as known in the world. We completed that in terms of the learning. There are also additional concluding shlokas that we will see in today's class. Before we go, that's what we will do in today's and the next week's class also. But before that, what we will do is, since all of us have learnt together the chanting of the Vishnu Sahasranama, today all of us will chant the Sahasranama, complete Sahasranama together. That is what we will do. I will be showing on the screen the Devanagari or the Sanskrit script. So if you want only the Devanagari or the Sanskrit script, not the English one. So if somebody, if others are others need other script, please take it and keep it ready of your choice, right? So that's what we will do. So we'll do the complete Parayanam, hope to finish in 35 minutes, and then we will learn the new shlokas. That's what we will do. And many of you have registered for the Bhagavat Samarpanam of the Vishnu Sahasranama, which is both Parayanam and Smaranam. Thank you for your registrations. We will let you know the dates when will this be done shortly. Very shortly we will let you know. And if there are still people who are interested, you can still do it. I guess the link is still open. You can still do the registration. Also, what will be more happy is that if more and more people do the Smaranam, that will be all the more good. So with that, we will go to the Parayanam of this. So I will be doing the Parayanam. So you will be on unmute. You will be on mute, and you'll also do the Parayanam along with. So all will do the Parayanam together. So hopefully by the time we start Vishwam Vishnu Shatkaro, we will have about 100 people. We have about 70 people now. So if we have about 100 people, 100 into 1000 names, that is the kind of punya that all of us will get. So we'll try to chant the Vishnu Sahasranama together in today's class. With that, we will start. Om Shuklambaradharam Vishnum Shashivarnam Chaturbhujam Prasannavadanan Dhyayet Sarvavignopashantaye Narayanan Namaskritya Naran Chaiva Narottamam Devim Saraswatim Vyasan Tato Jayamudirayet Vyasam Vasishthanaptaram Shakteh Pautramakalmasham Parasharatmajam Vande Shukatatantaponidhim Vyasaya Vishnu Rupaya Vyasa Rupaya Vishnave Namo Vai Brahma Nidhaye Vasisthaya Namo Namaha Avikaraya Shuddhaya Nityaya Paramatmane Sadaika Rupa Rupaya Vishnave Sarvajishnave Yasya Smarana Matrena Janma Samsara Bandhanat Vimuchyate Namastasmai Vishnave Prabhavishnave Om Namo Vishnave Prabhavishnave Shri Vaishampayana Uvacha Shrutva Dharmana Sheshena Pavanani Cha Sarvashah Yudhishthira Shantanavam Punarevabhyabhashata Yudhishthira Uvacha Kimekam daivatam loke kim vapyekam parayanam Stuvantah kankamarchamtah prapnuyurmanava shubham Ko dharmah sarvadharmanam bhavatah paramo matah Kinjapanmuchyate jamturjanma samsara bandhanat Bhishma uvacha Jagat prabhun devadevam anantam purushottamam Stuvannama sahasrena purushah satatothitah Tameva charchayan nityam bhaktya purushamavvyayam Dhyayan stuvannamasyamscha yajamanastameва cha Anadinidhanam vishnum sarvalokamaheshwaram Lokadhyaksham stuvannityam sarvaduhkhatigo bhavet Brahmanyam sarvadharmajnam lokanam kirtivardhanam Lokanatham mahadbhutam sarvabhuta bhavodbhavam Yesha me sarvadharmanam dharmodhigatamo matah Yadbhaktya pundarikaksham stavairarchennarah sada Paramayo mahattejah paramayo mahattapah Paramayo mahadbrahma paramayah parayanam Pavitranam pavitrayo mangalanam cha mangalam Daivatan daivatanam cha bhutanam yo vyayah pita Yatah sarvani bhutani bhavantyadi yugagame Yasmimscha pralayam yanti punareva yugakshaye Tasya loka pradhanasya jagannathasya bhupate Vishnornama sahasram me shruṇu pāpa bhayāpaham Yāni nāmāni gaunāni vikhyātāni mahātmanah Rishibhih parigītāni tāni vakṣāmi bhūtaye Rishirnāmnām sahasrasya vedavyaso mahāmunihi Chhandonushtup tatha devo bhagavan devaki sutah Amritanshudbhavo bijam shaktir devaki nandanah Trisama hridayantasya shantyarthe viniyujyate Vishnun jishtum mahavishnum prabhavishnum maheshwaram Aneka rupa daityantan namami purushottamam Asya Shri Vishnor Divya Sahasranama Stotra Mahamantrasya Shri Vedavyaso Bhagavan Rishihi Anushtup Chandah Shri Mahavishnuh Paramatma Srimannarayano Devata Amritanchudbhavo Bhanuriti Bijam Devaki Nandana Srashteti Shaktihi Udbhavah Kshobhano Deva iti Paramo Mantrah Shankhabhrinnandaki Chakriti Kilakam Sharngadhanva Gadadhara ityastram Rathangapani Rakshobhya iti Netram Trisama Samagas Sameti Kavacham Anandam Parabrahmeti Yonihi Rutusudarshanah Kala iti Digbandhah Shri Vishwarupa iti Dhyanam Shri Mahavishnu Prityarthe Sahasranama Parayane Viniyogah Dhyanam Kshirodanvat Pradesheshu cha Manivilasatsaikatermauktikanam Mala Kliptasanasthasphatikamani Nibhairmauktikaiर्मण्डिताङ्गः. शुभ्रैरभ्रैरदभ्रैरुपरि विरचितैर्मुक्तपीयूषवर्षैः आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः। भूः पादव्यस्य नाभिर्व्यदसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाशिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः। अन्तस्थं यस्य विश्वं सुरनरखगो भोगि गन्धर्वदैत्यैः चित्रं रं रम्यते तन्त्रिभुवनवपुषं विष्णुमीशन्नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथं मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम्। नमः समस्तभूतानामादिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम्। छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतं चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमागतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदान्नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः सर्वः शिवस्थाणुर्भूताधिर्निधिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषीकेशः पद्मनाभोऽमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठस्थविरो ध्रुवः अग्राह्यः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धाम पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमे धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताः प्रजाभवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषाकपिरमेयात्मा सर्वयोगविनिःसृतः वसुर्वसुमना सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवाः अमृतः शाश्वतस्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षो धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनिः पुनर्वसुः उपेन्द्रो वामनः प्रांशुरमोघः शुचिरूर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्य वपुः श्रीमानमेयात्मा महादिधृक् महेश्वासो महीभर्ता श्रीनिवासः सताङ्गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापतिः। अमृत्युः सर्वदृक्सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः विश्रुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्यः सत्यपराक्रमः निमिषो निमिषस्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः सम्प्रमर्दनः अहः संवर्तको वह्निरनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृग्विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः असङ्ख्येयो प्रमेयात्मा विशिष्टः शिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिदः सिद्धिसाधनः वृषाही वृषभो विष्णुर्वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः वर्धनो वर्धमानश्च विविक्तश्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपः शिपिविष्टः प्रकाशनः ओजस्तेजोद्युतिधरः प्रकाशात्मा प्रतापनः वृद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुर्भास्करद्युतिः अमृतांशुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवन्नाथः पवनः पावनो नलः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद्दिगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनं दजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानमप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलशतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलशरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरो महाभागो वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्द्धिः परमस्पष्टस्तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नो व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठे परिग्रहः उग्रः संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूर्धर्मयोपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोजितक्रोधो वीरबाहुर्विदारिणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृते वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धर्मकृद्धर्मी सदसक्षरमक्षरम् अविज्ञाता सहस्रांशुर्विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपोमृतपः सोमः पुरुजित्पुरुषत्तमः विनयोजयः सत्यसन्धो दाशार्हः सात्वतां पतिः जीवो विनीता साक्षी मुकुन्दो मितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यो जितामित्रः प्रमोदनः आनन्दोऽनन्दनोऽनन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षो महाशृङ्गः कृतान्तकृते। महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तश्चक्रगदाधरः वेधास्वाङ्गोजितः कृष्णो दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगहानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिवस्पक्सर्वदृग्व्यासो वाचस्पतिर्योनिजः त्रिसामासामगस्साम निर्वाणं भेषजं भिषक् सन्न्यासकृच्छमः निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदस्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीधः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गश्शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्चक्षुरनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिर्विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नोऽमितविक्रमः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिः हरिः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्यवपुर्विष्णुर्वीरो नन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमना हविः सद्गतिः सत्कृतिः सत्ता सद्भूतिः सत्परायणः शूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावासो वासुदेवः सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोऽथापराजितः विश्वमूर्तिर्महामूर्तिर्दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्तः शतमूर्तिश्शताननः एकोनैकः स वः कः किं यत्तत्पदमनुत्तमम् लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी वीरः विषमशून्यो घृताशीरचलश्चलः अमानीमानदो मान्यो लोकस्वामी त्रिलोकधक् सुमेधा मेधजोदन्यः सत्यमेधाधराधरः तेजो वृषोद्युतिधरः सर्वशस्त्रभृतां वरः प्रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेदविदेकपात् समावर्तो निवृत्तात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिः शुभाङ्गो लोकसारङ्गसुतन्तुस्तन्तुवर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुन्दरः सुन्दो रत्ननाभः सुलोचनः अर्को वाजसनशृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्ववागीश्वरेश्वरः महाहृदो महागर्तो महाभूतो महानिधिः कुमुदः कुन्दरः कुन्दः पर्जन्यः पावनोऽनिलः अमृतांशोऽमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिच्छत्रुतापनः न्यग्रोधो दुम्बरोऽश्वत्थश्चाणूरान्दनिषूदनः सहस्रार्चिः सप्तजिह्वः सप्तैधाः सप्तवाहनः अमूर्तिरनगोचिन्त्यो भयकृत भयनाशनः अणुबृहत्कृशस्थूलो गुणनिर्गुणो महान् अधृतस्वधृतस्वास्यः प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगीशः सर्वकामदः आश्रमः क्षमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्ह प्रियकृत् प्रीतिवर्धनः। विहाय सगतिर्ज्योतिसुरुचिहृतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजोऽग्रजः अनिर्भिन्नः सदामर्षि लोकाधिष्ठानमद्भुतः सनात् सनातनतमः कपिलः कपिर्व्ययः स्वस्ति स्वस्ति कृत्स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरौद्रः कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणां वरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो नन्तश्रीर्जितमन्युर्भयापहः चतुरश्रोगभीरात्मा विदिशो व्यादिशो दिशः अनाधिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जन जन्माधिर्भीमो भीमपराक्रमः आधारनिलयो धाता पुष्पहासः प्रजाग्रह ऊर्ध्वगः सत्पथाचार प्राणदः पणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवस्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृद्यज्ञी यज्ञभुग्यज्ञसाधनः यज्ञान्तकृद्यज्ञगुह्यमन्नमन्नादयेव च आत्मयोनिस्वयं जातो वैखानः सामगायनः देवकीनन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खबृन्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ओं नम इति वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतो वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतो वनमाली गदीशार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान् नारायणो विष्णुर्वासुदेवोऽभिरक्षतो श्रीवासुदेवोऽभिरक्षतो ओं नम इति। इतीदं कीर्तनीयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानामशेषेण प्रकीर्तितं य इदं शृणुयान्नित्यं यश्चापि परिकीर्तयेत् नाशुभं प्राप्नुयात् किञ्चित् सोमुत्रेह च मानवः वेदान्तगो ब्राह्मणः स्यात् क्षत्रियो विजयी भवेत् वैश्यो धनसमृद्धः स्यात् शूद्रः सुखमवाप्नुयात् धर्मार्थी प्राप्नुयात् धर्ममर्थार्थी चार्थमाप्नुयात् कामानवाप्नुयात् कामी प्रजार्थी चाप्नुयात् प्रजाम् भक्तिमान्यः सदोत्थाय शुचिस्तद्गतमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यशः प्राप्नोति विपुलं याति प्राधान्यमेव च अचलां श्रियमाप्नोति श्रेयः प्राप्नोत्यनुत्तमं न भयं क्वचिदाप्नोति वीर्यं तेजश्च विन्दति भवत्यरोगोद्युतिमान् बलरूपगुणान्वितः रोगार्तो मुच्यते रोगात् बद्धो मुच्येतापन्नापदः दुर्गाण्यतिथिरत्याशु पुरुषः पुरुषोत्तमं स्तुवन्नाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवाश्रयो मर्त्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्म सनातनं न वासुदेव भक्तानामशुभं विद्यते क्वचित् जन्म मृत्युजराव्याधिभयं नैवोपजायते इमं स्तवमधीयान श्रद्धा भक्तिसमन्वितः युज्येतात्मसुखक्षान्ति श्रीधृतिस्मृतिकीर्तिभिः न क्रोधो न च मात्सर्यं न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां पुरुषोत्तमे जौषचन्द्रार्कनक्षत्रा खन्दिशो भूर्महोदधिः वासुदेवस्य वीर्येण विधृतानि महात्मनः ससुरासुरगन्धर्वं सयक्षोरगराक्षसं जगद्वशे वर्ततेदं कृष्णस्य सचराचरम् इन्द्रियाणि मनोबुद्धिः सत्त्वं तेजोबलं धृतिः वासुदेवात्मकान्याहुः क्षेत्रं क्षेत्रज्ञ एव च सर्वागमानामाचारः प्रथमं परिकल्पते आचारप्रभवो धर्मो धर्मस्य प्रभुरच्युतः ऋषयः पितरो देवा महाभूतानि धातवः जङ्गमाजङ्गमञ्चेदं जगन्नारायणोद्भवं योगो ज्ञानं तथा साङ्ख्यं विद्या शिल्पादिकर्म च वेदाशास्त्राणि विज्ञानं एतत् सर्वं जनार्दनात् एको विष्णुर्महद्भूतं पृथग्भूतान्यनेकशः त्रीन् लोकान् व्याप्य भूतात्मा भुङ्क्ते विश्वभुगव्ययः इमं सवं भगवतो विष्णोर्व्यासेन कीर्तितं पठेद्य इच्छेत् पुरुषश्रेयः प्राप्तुं सुखानि च। विश्वेश्वरमजं देवं जगतः प्रभुमव्ययं भजन्ति ये पुष्कराक्षं न ते यान्ति पराभवं न ते यान्ति पराभवोन्नमयति। अर्जुन उवाच पद्मपत्र विशालाक्ष पद्मनाभसुरोत्तम भक्तानामनुरक्तानां त्राता भव जनार्दन। श्रीभगवानुवाच यो मां नाम सहस्रेण स्तोतुमिच्छति पाण्डव सोऽहमेकेन श्लोकेन स्तुत एव न संशयः स्तुत एव न संशयवोन्नमयति। व्यास उवाच वासनाद्वासुदेवस्य वासितं भुवनत्रयं सर्वभूतनिवासोऽसि वासुदेव नमोऽस्तु ते। श्रीवासुदेव नमोऽस्तु तवोन्नमयति। पार्वत्युवाच केनोपायेन लघुना विष्णोर्नाम सहस्रकं पठ्यते पण्डितैर्नित्यं श्रोतुमिच्छाम्यहं प्रभो। ईश्वर उवाच श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। श्रीराम नाम वराननवोन्नमयति। ब्रह्मोवाच नमोऽस्त्वनन्ताय सहस्रमूर्तये सहस्रपादाक्षि शिरोरुबाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटियुगधारिणे नमः। सहस्रकोटियुगधारिणे नमवोन्नमयति। सञ्जय उवाच यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र श्रीर्विजयो भूतिर्ध्रुवा नेतिर्मतिर्मम। श्रीभगवानुवाच अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय संभवामि युगे युगे। आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। आर्ता विषण्णाः शिथिलाश्च भीताः घोरेषु च व्याधिषु वर्तमानाः संकीर्त्य नारायण शब्दमात्रं विमुक्तदुःखाः सुखिनो भवन्ति। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। धन्यवादः। I hope all of you did the chanting along with me when I was doing the chanting. Dhanyavadaha. With this we will move on to the additional concluding shlokas. So there are many people who will tell these additional shlokas. In many of the places they do not tell this also. However, these shlokas are we have learnt it in our guru tradition, and always good to learn and chant more Bhagavad shlokas. So we will learn these shlokas also. These are all again like the last few shlokas, very powerful shlokas. So today there are about 12 shlokas. Today we will learn 6 shlokas, and next class we will learn other 6 shlokas. Amogha asti va? आपदामपहर्तारम् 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 दातारं सर्वसम्पदाम् दातारं सर्वसम्पदाम् दातारं सर्वसम्पदाम् लोकाभिरामं श्रीरामम् लोकाभिरामं श्रीरामम्। लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। भूयो भूयो नमाम्यहम्। भूयो भूयो नमाम्यहम्। Intentionally in today's class I have not highlighted the Mahaprana Akshara and Visarga which and Anuswara which I used to highlight in the other classes, all these classes. The reason is by this time in last 30 plus classes, all of us, I'm assuming that we have learnt the art of listening and identifying where are the Mahaprana Aksharas and where are the Visargas and where are the Anuswaras. Let's say, for example, in the shlokas, Apadam Apahartaram Dataram, Apada as Anuswara followed by Dakara, Apadam Apahartaran Dataram, that's how it comes. Sarva Sampadam, Lokabhiramam, Bha is Mahaprana, Sri Ramam, Bhuyo Bhuyo, Bha is Mahaprana, Namamyaham. That's how it is chanted. Apadamapahartaram Dataram Sarvasampadam. आपदामपहर्तारं दातारं सर्वसम्पदाम्। आपदामपहर्तारं दातारं सर्वसम्पदाम्। लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। रश्मि। आर्तानामार्तिहन्तारम्। आर्तानामार्तिहन्तारम्। आर्तानाम् आर्तिहन्तारम्। भीतानां भीतिनाशनम्। भीतानां भीतिनाशनम्। भीतानां भीतिनाशनम्। द्विषदां कालदण्डन्तम्। द्विषतां कालदण्डन्तम्। द्विषतां कालदण्डन्तम्। रामचन्द्रं नमाम्यहम्। रामचन्द्रं नमाम्यहम्। रामचन्द्रं नमाम्यहम्। आर्तानामार्तिहन्तारं भीतानां भीतिनाशनम्। आर्तानामार्तिहन्तारं भीतानां भीतिनाशनम्। आर्तानामार्तिहन्तारं भीतानां भीतिनाशनम्। द्विषदां कालदण्डन्तं रामचन्द्रं नमाम्यहम्। द्विषतां कालदण्डन्तं रामचन्द्रं नमाम्यहम्। द्विषतां कालदण्डन्तं रामचन्द्रं नमाम्यहम्। आर्तानामार्तिहन्तारं भीतानां भीतिनाशनम्। द्विषदां कालदण्डन्तं रामचन्द्रं नमाम्यहम्। आर्तानामार्तिहन्तारं भीतानां भीतिनाशनं द्विषतां कालदण्डन्तं रामचन्द्रं नमाम्यहम्। आर्तानामार्तिहन्तारं भीतानां भीतिनाशनं द्विषतां कालदण्डन्तं रामचन्द्रं नमाम्यहम्। नमः कोदण्डहस्ताय। नमः कोदण्डहस्ताय। नमः कोदण्डहस्ताय। सन्धीकृतशराय च। सन्धीकृतशराय च। सन्धीकृतशराय च। खण्डिताखिलदैत्याय। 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 रामायापन्निवारिणे। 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 नमः कोदण्डहस्ताय सन्धीकृतशराय च। नमः कोदण्डहस्ताय सन्धीकृतशराय च। नमः कोदण्डहस्ताय सन्धीकृतशराय च। खण्डिताखिलदैत्याय रामायापन्निवारिणे। खण्डिताखिलदैत्याय रामायापन्निवारिणे। खण्डिताखिलदैत्याय रामायापन्निवारिणे। नमः कोदण्डहस्ताय सन्धीकृतशराय च। खण्डिताखिलदैत्याय रामायापन्निवारिणे। नमः कोदण्डहस्ताय सन्धीकृतशराय च। खण्डिताखिलदैत्याय रामायापन्निवारिणे। नमः कोदण्डहस्ताय सन्धीकृतशराय च। खण्डिताखिलदैत्याय रामायापन्निवारिणे। रामाय रामभद्राय। रामाय रामभद्राय। रामाय रामभद्राय। रामचन्द्राय वेधसे। रामचन्द्राय वेधसे। रामचन्द्राय वेधसे। रघुनाथाय नाथाय। रघुनाथाय नाथाय। रघुनाथाय नाथाय। सीतायाः पतये नमः। सीतायाः पतये नमः। सीतायाः पतये नमः। रामाय रामभद्राय रामचन्द्राय वेधसे। रामाय रामभद्राय रामचन्द्राय वेधसे। रामाय रामभद्राय रामचन्द्राय वेधसे। रघुनाथाय नाथाय सीतायाः पतये नमः। रघुनाथाय नाथाय सीतायाः पतये नमः। रघुनाथाय नाथाय सीतायाः पतये नमः। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। अग्रतः पृष्ठतश्चैव अग्रतः पृष्ठतश्चैव अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ पार्श्वतश्च महाबलौ पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ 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 रक्षेतां रामलक्ष्मणौ रक्षेतां रामलक्ष्मणौ रक्षेतां रामलक्ष्मणौ। अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ। अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ। अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ। अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ। सन्नद्धः कवची खड्गी सन्नद्धः कवची खड्गी सन्नद्धः कवची खड्गी चापबाणधरो युवा चापबाणधरो युवा चापबाणधरो युवा गच्छन् ममाग्रतो नित्यम् गच्छन् ममाग्रतो नित्यम् गच्छन् ममाग्रतो नित्यम् रामः पातु स लक्ष्मणः रामः पातु स लक्ष्मणः। रामः पातु स लक्ष्मणः। सन्नद्धः कवची खड्गी चापबाणधरो युवा। सन्नद्धः कवची खड्गी चापबाणधरो युवा। सन्नद्धः कवची खड्गी चापबाणधरो युवा। गच्छन् ममाग्रतो नित्यं रामः पातु स लक्ष्मणः। गच्छन् ममाग्रतो नित्यं रामः पातु स लक्ष्मणः। गच्छन् ममाग्रतो नित्यं रामः पातु स लक्ष्मणः। सन्नद्धः कवची खड्गी चापबाणधरो युवा। गच्छन् ममाग्रतो नित्यं रामः पातु स लक्ष्मणः। सन्नद्धः कवची खड्गी चापबाणधरो युवा। गच्छन् ममाग्रतो नित्यं रामः पातु स लक्ष्मणः। सन्नद्धः कवची खड्गी चापबाणधरो युवा। गच्छन् ममाग्रतो नित्यं रामः पातु स लक्ष्मणः। धन्यवादः। I guess we'll stop there. Whoever wants to chant, practice chanting these 6 shlokas that we learned today, we can do it. You can start raising your hands. We will come there. But before that, we will chant all the 6 shlokas once together. Amogha. Apadamapahartaram dataram sarvasampadam lokabhiramam shriramam भूयो भूयो नमाम्यहम्। आपदामपहर्तारं दातारं सर्वसम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। आर्तानामार्तिहन्तारं भीतानां भीतिनाशनं द्विषदां कालदण्डन्तं रामचन्द्रं नमाम्यहम्। आर्तानामार्तिहन्तारं भीतानां भीतिनाशनं द्विषतां कालदण्डन्तं रामचन्द्रं नमाम्यहम्। नमः कोदण्डहस्ताय सन्धिकृतशराय च खण्डिताखिलदैत्याय रामायापन्निवारिणे। नमः कोदण्डहस्ताय सन्धिकृतशराय च खण्डिताखिलदैत्याय रामायापन्निवारिणे। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। रामाय रामभद्राय रामचन्द्राय वेधसे रघुनाथाय नाथाय सीतायाः पतये नमः। अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ। अग्रतः पृष्ठतश्चैव पार्श्वतश्च महाबलौ आकर्णपूर्णधन्वानौ रक्षेतां रामलक्ष्मणौ। सन्नद्धः कवची खड्गी चापबाणधरो युवा। गच्छन् ममाग्रतो नित्यं रामः पातु स लक्ष्मणः। सन्नद्धः कवची खड्गी चापबाणधरो युवा गच्छन् ममाग्रतो नित्यं रामः पातु स लक्ष्मणः। धन्यवादः। We will go back. Mahesh Kumar VK, yourself muted, you can unmute. Apadam apahārtāram. Ram Ram. Apadam apahārtāram दातारं सर्वसम्पदम् सम्पदां लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहम्। You should stress on the Mahapranas. Lokabhiramam Shriramam Bhuyo Bhuyo Namamyaham. You should stress on the Mahapranas. Can my sister also sing? Sure. Same shloka. Apadamapahartaram dataram sarvasampadam lokabhiramam shriramam bhuyo bhuyo namamyaham. Uttamam. Very nice. धन्यवादः। भूषिता बालाजी। I guess you're self muted. Bhushita Balaji. Maybe you're not able to come. Okay, we'll wait. Rudresha C. Ram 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 sir. Ram Ram Ram. Namah Kodandahastaya. Namah Kodandahastaya Sandhikritasharaya cha Kanditakhila Daityaya Ramaya Pannivarine. Uttamam. So again, you have to stress on the Mahaprana. Sandhikritasharaya cha Khanditakhila Daityaya. You have to note the Mahapranas. Dhanyavadah. Okay, sir. Ashok Gudsurkar. Namaste, Mohdaya. Namaste. Ramaya Ramabhadraya. Hello. Hari Om, sir. Hari Om, Hari Om. I got two questions. One is, why do you recite three times at Vanamali Gadi Sharangi, then the Arthan Vishanna, and also Sri Rama Ramiti Ramiti? Why do we recite three times? What is the reason for that? Okay. So if I get into the reasons, it will go for, like Vishwanath Mahodaya told in the last class, if we go for that, the explanation itself will go for three classes. We will try to do it in some, we'll try if we can cover it in some other place, in some other course or so. But for now, yes, let's keep that as it is done three times. But for now, yes, three times. For now, we can end. These are maybe you can take it as prominent shlokas. For now, we will take only at that much. Why? What is the prominence? What is the importance? There is a big, for each shloka and each word of that has a big commentary. We can go into that in some other course or so. Okay, okay. Dhanyavad. Second question is, today's shloka what we have learned, they are from Ramraksha Stotra or Rama's Stuti. So there is any significance in that attaching these shlokas to Sahasranam? Good question. Again, these are all, so what has happened is this has come as the parampara in with our guru, with who taught us and all those things. These are all supposed to be like the way the Vishnu Sahasranama is to be chanted by every day by everyone. So like that, these are also the shlokas which to be done the parayanam every day by everyone. So that's how they have included along with the Vishnu Sahasranama. Again, I'm keeping this only here. I'm not getting into the deep meaning of Each of why is this included, etc. I'm not getting into it, but for now, when we do the Vishnu Sahasranama Parayana, add these also into the Parayana as a concluding shlokas. That is what I will say, and I will stop there. One more last question is that his last video of Vishwanathan is uploaded in the this one last video Vishwanathan. I will check and confirm. I'm not sure. If it is not uploaded, it will be uploaded for sure. I have unfortunately I couldn't check this week. I will check if it is uploaded. If it is not uploaded, it will be uploaded in next couple of days. Really, sir, I thank you for that. That is, you know, very nice explanation you have given last time also, that is for Dhyanam Shloka, and also now also. Really, very much, very nice. Yeah. Okay. Yes, now that's what I thought. That is the humbleness or the simpleness of Vishwanath Mahodaya. Yeah, Bhusita Balaji, please wait. I will come. Mahodaya, can you chant the Ramaya Ramadhaya shloka now? Okay. Then I will do it. Ramaya Ramabhadraya Ramachandraya Vedase Raghunathaya Nathaya Sitaya Pataye Namaha. Dhanyavadah. Dhanyavadah. Bhushita Balaji, you can do the next one now. Agratah Prishtatascaiva. Now you are on mute. Agratah Prishtatascaiva Parshvatascha Prashvatascha Mahabhalu. Parshva. First is pa, then ra. Parshvatascha. Parshvatascha Mahabhaluhu. Mahabalau. Mahabalau. Akarna. Akarna. Purnada. Purnada. Dhanvanau. Akarna Purna Dharvanu Raksheshtham Rama Lakshmanau. Rakshetam. Rakshetam Rama Lakshmanau. Rama Lakshmanau. Uttamam. Very good. Keep practicing. Dhanyavadah. Sudha K. Ram Ram Ram. Ram Ram Ram. Sannadhah. Sannadhah kavachi khadgi chapabanadharo yuva gachan mamagrato nityam ramah patu salakshmanah. Uttamam. Uttamam. Dhanyavadah. Thank you. I guess we are out of time now, 8:30 already. Sorry for the people who have raised hand and couldn't chant. We'll see if we can make it next week. Also, we will see next week if all of you can chant one by one. I will try to give a chance for as many people, but it could take a lot more time. 1 hour might not be enough, but we will see how we can do that. Next week, we'll try to give chance for many more people for chanting. Again, as always, the request is that please continue chanting Vishnu Sahasranama every day. Please continue chanting. That itself will remove the kantaka that has come to the world today. Please continue your prayers for the Lokakshema. Dhanyavadaha. Ram Ram Ram. Shubham Bhuyat. Next week we'll meet. So there is a class is there next week also. We will meet in our next class. Ram Ram Ram.